लिब्रियोफिस काल्क सामग्री प्रारूपणम् इत्यस्मिन् स्पोकेन ट्यूटोरियल् मध्ये स्वागतम्। पाठेऽस्मिन् पठामः सीमा प्रारूपणं, पृष्ठभूमिवर्णाः, ऑटोमेटिक रैपिंग उपयुज्य लेख्यस्य अनेक सीमानां प्रारूपणं, कक्षाणां विलीनीकरणं, कक्षे विन्यस्तुम् अक्षरस्य संकुचनम्। वयमत्र ऑपरेटिंग सिस्टम त्वेन उबुन्तु लिनक्स संस्करणं 10.4 लिब्रियोफिस सम्पुट संस्करणं 334 च उपयुञ्ज्महे। प्रथमं लिब्रियोफिस काल्क मध्ये सीमा प्रारूपण विषये पठामः। अस्माकं पर्सनल फाइनान्स trackerओड्स् सञ्चिकाम् उद्घाटयामः। विशिष्टस्य कक्षस्य कृते, कक्षाणां संवर्गस्य कृते वा सीमानां प्रारूपणं कर्तुं शक्यम्। यथा सीरियल नंबर, आइटम, कॉस्ट, स्पेंट, रिसीव्ड, डेट, अकाउंट चैतानि शीर्षकाणि दत्वा कक्षान् प्रारूपयामः। तर्हि SN इत्यनेन सम्बद्धं कक्षं नुदामः। अधुना मूषकस्य वामपिञ्जं नुदन्नेव तं शीर्षकयुक्तेषु कक्षेषु कर्षतु। शीर्षकाणि समाविशन्त्याः सम्पूर्णपङ्क्तेः चयनानन्तरं फॉर्मेटिंग टूलबार उपरि बॉर्डर्स् चित्रकं नुदतु। विविध सीमा शैलीभिः सह अधस्तारकः नाम ड्रॉप डाउन बॉक्स उद्घटति। सीमासु अन्वेतुम् एतत् प्रकारस्थ इष्टां शैलीं नुदतु। अहम् अन्तिमं पर्यायं नुदामि। वयं पश्यामः यत् अस्मच्चयन प्रकारानुगुणं सीमाः प्रारूपिताः। इदम् अपाकुर्मः। चिताः कक्षाः अद्यापि प्रकाशिताः सन्ति। चयने दक्षिणेन नुदतु। फॉर्मेट् सेल्स् पर्यायं चिनोतु च। अधुना बॉर्डर्स् tab नुदतु। भवान् लाइन अरेंजमेंट, लाइन स्पेसिंग टु कन्टेन्ट्स्, शैडो स्टाइल च निमित्तं पर्यायान् पश्यति। एषु दृश्यमानं प्रत्येकं काल्क इत्यस्य उत्सर्गविन्यासः अस्ति, किन्तु यथा आवश्यकम् एषु कस्मिन्नपि परिवर्तनं शक्यम्। यूजर डिफाइन्ड इत्यस्य अधः चयनं दर्शयत् पूर्वदर्शनस्य लघु गवाक्षः दृश्यते। डिफॉल्ट इत्यस्य अधः अहं तृतीयं पर्यायं चिनोमि। तद् पूर्वदर्शन गवाक्षे प्रतिबिम्बितम्। अहं स्टाइल, विड्थ, कलर च अपि परिवर्तिष्ये। पुनः पूर्वदर्शन गवाक्षे परिवर्तनं लक्षयतु। सामग्रेः कृते अवकाशकल्पनाय सिंक्रोनाइज इति पर्यायः सक्रियः, इत्युक्ते समेषाम् उपान्तानां कृते समानः अवकाशः कल्पितः भवति। इदम् असक्रियं कर्तुं शक्यं, यथावश्यकं च उपान्तं परिवर्तयितुं शक्यम्। अहं टॉप तथा च बॉटम उपान्तं 1.4 पॉइंट इति परिवर्ते। भवान् विविध छायाशैलीः स्व इच्छानुगुणं विचिनोतु। ओके नुदतु। इदं चितानां कक्षाणां कृते चितां शैलीं कल्पयेत्। सीमा प्रारूपणं कथं कर्तव्यम् इति पठनानन्तरम् अधुना पठामः कक्षाणां कृते पृष्ठभूमिवर्णः कथं दातव्यः इति। कक्षाणां कृते पृष्ठभूमिवर्णं दातुं काल्क फॉर्मेटिंग टूलबारस्थं बैकग्राउंड कलर इति पर्यायं कल्पयति। अधुना तत् कथं कार्यम् इति पठामः। यथा शीर्षकाणि समाविशतां कक्षाणां कृते पृष्ठभूमिवर्णं दद्मः, तर्हि प्रथमं तावत् शीर्षकयुतं SN इति अनेन सम्बद्धं कक्षं नुदामः। अधुना मूषकस्य वामपिञ्जं नुदन्नेव तं शीर्षकयुतकक्षेषु कर्षतु। शीर्षकयुतायाः सम्पूर्णपङ्क्तेः चयनानन्तरं फॉर्मेटिंग टूलबार मध्ये बैकग्राउंड कलर पर्यायं नुदतु। पॉपअप मेनु उद्घटति, यत्र भवान् पृष्ठभूमिवर्णत्वेन इष्टं वर्णं चेतुं शक्नोति। ग्रे वर्णं नुदामः। दृश्यते यत् शीर्षकाणां कृते कक्षपृष्ठभूमिवर्णः ग्रे अभवत्। काल्क लेख्यस्य अनेकसीमानां प्रारूपणार्थं विविध पर्यायान् कल्पयति। प्रथमः ऑटोमेटिक रैपिंग इत्यस्य उपयोगः। एकस्मिन् कक्षे लेख्यस्य अनेक सीमाः निवेष्टुम् ऑटोमेटिक रैपिंग उपयोक्तारम् अनुमन्यते। तत् कथं कार्यम् इति पश्यामः। अधुना अस्माकं पर्सनल फाइनान्स trackerओड्स् शीत् मध्ये रिक्तं कक्षं नुदामः। यथा कक्षक्रमाङ्कं B12 इति नुदामः। अधुना कक्षं दक्षिणेन नुदतु, ततश्च फॉर्मेट् सेल्स् पर्यायं नुदतु। अधुना संवादपिटके अलाइनमेंट tab नुदतु।
संवादपिटकस्य अधोभागे व्रैप टेक्स्ट् ऑटोमेटिकली पर्यायं नुदतु। तस्मात् च ओक पिञ्जं नुदतु। अधुना वयं टङ्कयामः दिस् इस् अ पर्सनल फाइनान्स ट्रैकर, इट इस् वेरी यूजफुल। भवान् पश्यति यत् एकस्मिन् कक्षे अनेकानि वाक्यानि समाविष्टानि। परिवर्तनानि अपाकुर्मः। ऑटोमेटिक रैपिंग पठनानन्तरं वयम् अधुना पठामः काल्क मध्ये कक्षाः कथं विलीनीकर्तव्याः इति। अस्माकं पर्सनल फाइनान्स ट्रैकर.ods सञ्चिकायां यदि वयं SN शीर्षक संबद्धान् क्रमाङ्कं समाविशतां कक्षान् तत्सम्बद्धानि पदानि च विलीनीकर्तुम् इच्छामः तर्हि प्रथमं SN इत्यस्य अधः डेटा एंट्री 1 इत्यत्र नुदतु। अधुना कीलफलकस्थं shift कीलं नुदन्नेव सालारी इति पदसम्बद्धं कक्षं नुदतु। एतद् विलीनीकर्तव्यं कक्षद्वयं प्रकाशयति। अग्रे मेनु बार मध्ये फॉर्मेट् पर्यायं ततः च मर्ज सेल्स् पर्यायं नुदतु। उद्भवति साइड बार मध्ये मर्ज सेल्स् पर्यायं नुदतु। कक्षद्वयस्य अपि सामग्रीम् एकस्मिन् कक्षे नेतुम् आविर्भवति संवादपिटके येस् पर्यायं नुदतु। भवान् पश्यति यत् चितं कक्षद्वयमपि एकस्मिन् विलीनं तथा च सामग्री अपि तस्मिन्नेव। अधुना Ctrl+Z युगपत् नुदित्वा अस्माभिः कृतं विलीनीकरणम् अपाकुर्मः। अग्रे वयं कक्षे विन्यस्तुं लेख्यस्य सङ्कुचनं कथं कार्यम् इति पठामः। कक्षे विन्यस्तुं कक्षस्थ सामग्रेः फॉन्ट आकारः स्वतः एव समीभवति। पठामः तत् कथं कार्यम् इति। B14 इत्यनेन सङ्केतिते कक्षे This is for the month of January इति लेख्यं टङ्कयामः। भवान् पश्यति यत् लेख्यं कक्षे न विन्यस्ति। लेख्यस्य सङ्कुचनं कर्तुं प्रथमं B14 इत्यनेन सङ्केतितं कक्षं नुदामः। अधुना मेनु बार मध्ये फॉर्मेट् पर्यायं ततः च सेल्स् इत्यत्र नुदतु। अथवा कक्षं दक्षिणेन नुदतु फॉर्मेट् सेल्स् इत्यत्र नुदतु च। भवान् पश्यति यत् फॉर्मेट् सेल्स् संवादपिटकः उद्घटति। संवादपिटके अलाइनमेंट टैब नुदतु। संवादपिटकस्य अधोभागे श्रिंक टू फिट सेल साइज चयनिकां नुदतु। ततश्च ओक पिञ्जं नुदतु। भवान् पश्यति यत् सम्पूर्णं लेख्यं सङ्कुचति, फॉन्ट आकारं न्यूनीकृत्य च स्वतः एव समीभवति, येन B14 सङ्केतिते कक्षे लेख्यं विन्यस्ति। परिवर्तनानि अपाकुर्मः। अत्र लिब्रियोफिस काल्क विषयकं स्पोकेन ट्यूटोरियल समाप्यते। अस्माभिः पठितं संक्षेपेण काल्क मध्ये सीमाप्रारूपणं, पृष्ठभूमिवर्णाः, ऑटोमेटिक रैपिंग उपयुज्य लेख्यस्य अनेकसीमानां प्रारूपणं, कक्षाणां विलीनीकरणं, कक्षे विन्यस्तुम् अक्षरस्य सङ्कुचनं। व्यापक परीक्षा स्प्रेडशीट् practice.ods शीट् उद्घाटयतु। सर्वाणि शीर्षकाणि चिनोतु। शीर्षकाणां कृते पृष्ठभूमिवर्णं नीलं करोतु। ऑटोमेटिक रैपिंग उपयुज्य दिस् इस् अ डिपार्टमेंट स्प्रेडशीट् इति टङ्कयतु। कक्षे विन्यस्तुं लेख्यमिदं सङ्कुचतु। अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकेन ट्यूटोरियल प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैंडविड्थ नास्ति तर्हि अवारोप्य द्रष्टुं शक्यम्। स्पोकेन ट्यूटोरियल गणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org सम्पर्कं करोतु। स्पोकेन ट्यूटोरियल प्रकल्पः टॉक टू अ टीचर प्रकल्पभागः। असौ नेशनल मिशन ऑन एजुकेशन थ्रू ICT MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतम्। सम्पर्कार्थं धन्यवादाः।